एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् एवं तावद् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे हि आदिमे लब्धजन्मा ब्रह्मा भूयः त्वद् त एव आप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमिदान्यहानि तावन्मिदाश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टेर्नैमित्तिकप्रलयमाहुरदोऽस्य रात्रिम् सः अयं चतुर्युगसहस्रम् इतानि अहानि तावन्मिताः चरजनीः बहुशः निनाय निद्रादि असौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयम् आहुः अधः अस्य रात्रिम् अस्मादृशां पुनरहर्मुगकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवल्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदाभिसृष्टि अस्मादृशां पुनः अहर्मुगकृत्यतुल्यां सृष्टिं करोति अनुदिनं सः भवत्प्रसादात् प्राग् ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधन समाह अस्ति तदा अभिसृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपमेकं परार्धमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् 50 अब्धम् अधुना स्ववयोः अर्धरूपम् एकं परार्धम् अधिवृत्य हि वर्तते असौ तत्र अन्त्यरात्रि जनितान् कथयामि भूमन् पश्चाद् दिन अवतरणे च भवद्विलासान् दिनावसाने दसरोजयोनि सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति त्वज्जडरं समीयुस्तदेदमेकार्णवमास विश्वम् दिन अवसाने अदसरोजयोनिः सुषुप्ति कामः त्वयि सन्निलिल्ये जगन्ति च त्वज्जडरं समीयुः तदा इदम् एकार्णवम् आस विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवल् स्वरूपा स्वयोगनिद्रा परिमुद्रितात्मा तव एव वेशे फणिराजिशेषे जल एकशेषे भुवने स्मशेषे आनन्द सान्द्र अनुभव स्वरूपः
स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशदा किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्राखिलजीवधाम्ना कालाख्यशक्तिं प्रलय अवसाने प्रबोधय इति आदिशदा किल आदौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्र अखिल जीवधाम्ना चादुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति प्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनाथा चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्त पुनः अद्वितीये कालाख्यशक्तिः प्रथम प्रबुद्धा प्रबोधयत् त्वां किल विश्वनाथ विबुध्यजत्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मदया निजान्त स्थितेषु विश्वेश ददाद दृष्टिम् विबुध्यजत्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेषु एव सूक्ष्म आत्मदया निज अन्तस्थितेषु निजान्तः स्थितेषु विश्वेश ददाद दृष्टिम् ततस्त्वदीयादयिनाभिरेन्द्रादुदञ्जितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् ततः त्वदीयाद् अयि नाभिरेन्द्राद् उदञ्जितं किञ्चन दिव्यपद्मं निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेदम्बोरुहकुट्मलं ते कळेबरात्तोयपदे प्ररूढम् बहिर्निरीदं परिदस्फुरद्भिः स्वदामभिर्द्वान्दमलं न्यकृन्दत् तद् एतद् अम्बोरुहकुट्मलं ते कळेबरात् तोयपदे प्ररूढं बहिः निरीदं परिदः स्फुरद्भिः स्वदामभिः द्वान्दम् अलं न्यकृन्दत् संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीद् स्वयं प्रबुद्धाखिल वेदराशि संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद् वीर्यधृते सरोजे सः पद्मजन्मा विधिः आविरासीद् स्वयं प्रबुद्ध अखिल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनि अनन्दभूमा मम रोगराशिं निरुन्दिवादालय वास विष्णो अस्मिन् परात्मन् ननु पात्मकल्पे त्वम् इत्थम् उत्थापित पद्मयोनिः अनन्दभूमा मम रोगराशिं निरुन्धि वादालय वास विष्णो।